भवशतायुषी प्रार्थयामहे भवशतायुषी ईश्वरः सदा त्वां च रक्षतु ईश्वरः सदा त्वां च रक्षतु पुण्यकर्मणा कीर्तिमर्जय पुण्यकर्मणा कीर्तिमर्जय जीवनं तव भवतु सार्थकम् जीवनं तव भवतु सार्थकम् जन्मदिनमिदं अयि प्रियसखे जन्मदिनमिदम् अयि प्रियसखे शन्तनोतु ते सर्वदा मुदं शन्तनोतु ते सर्वदा मुदं सर्वदा मुदं सर्वदा मुदम् संस्कृतस्य सेवनं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनु समर्पणम् संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनु जन्मदिनमिदं अयि प्रियसखे जन्मदिनमिदं अयि प्रियसखे शन्तनोतु ते सर्वदा मुदं शन्तनोतु ते सर्वदा मुदं प्रार्थयामहे भवशतायुषी प्रार्थयामहे भवशतायुषी ईश्वरः सदा त्वां च रक्षतु ईश्वरः सदा त्वां च रक्षतु पुण्यकर्मणा कीर्तिमर्जय पुण्यकर्मणा कीर्तिमर्जय जीवनं तव भवतु सार्थकम् जीवनं तव भवतु सार्थकम् जन्मदिनमिदं अयि प्रियसखे जन्मदिनमिदम् अयि प्रियसखे शन्तनोतु ते सर्वदा मुदं शन्तनोतु ते सर्वदा मुदं सर्वदा मुदं सर्वदा मुदम् संस्कृतस्य सेवनं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनु समर्पणम् संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनु जन्मदिनमिदं अयि प्रियसखे जन्मदिनमिदं अयि प्रियसखे शन्तनोतु ते सर्वदा मुदं शन्तनोतु ते सर्वदा मुदं प्रार्थयामहे भवशतायुषी प्रार्थयामहे भवशतायुषी ईश्वरः सदा त्वां च रक्षतु ईश्वरः सदा त्वां च रक्षतु पुण्यकर्मणा कीर्तिमर्जय पुण्यकर्मणा कीर्तिमर्जय